नागाकनकदर्शनं सूर्य भगवान् स्वामिदाजं पूर्णप्रसादसर्वविद्यास्य स्वामिद महामूर्तिघं ब्रह्मं गुरुमहारुद्रगोणिनवदस्य प्रजाजनः अश्वमेध प्रचोद सूर्य भगवान् गुरुमङ्गलरूपेण परब्रह्मस्य नवहग्नियोग नवधान्य पूर्णवस्यान पूर्ण आदिशर्वविद्यप्रजाः चन्द्रमङ्गलरूपे परब्रह्मक्षः सूर्यचन्द्रस्याः त्रिबोधन वृत्य एकदस्यान पूर्णमहागुरुमङ्गलरूपे परब्रह्मस्यः गुरु परिपूर्ण समर्पणम मकार एकदस्य महादेवाय नमः। आगादना सर्वविद्यास्य स्वामिदाः पूर्णस्य समर्पणम ब्रह्मणः वेद विद्यानां सर्वमंगल भक्षणं कामनस्यः विद्याजनाय मामं वेद विद्या परिपूर्ण महाविद्यास्यं वेदं पदादन सर्वमंगलश्रवत्यस्य संपूर्णाभ्य प्राप्तिर्नास्य समर्पणमाजप्रदीतं ब्रह्मणः ब्रह्मं गुरुमहारुद्रावस्य श्रीराज सर्वविद्याः एकश्रुत्या ब्राह्मणुद्र प्रजाय समर्पणः आगमस्य समर्पयादे वेदं हामीनि भुवनपूर्णाभ्यं ब्रह्म गौरी कामदस्यं सर्वमङ्गलकनकदस्याम् अगालक्ष्मीः आनन्दप्रजाः कामदेवी अखिलाण्ड पशुधनवस्य निवेद सर्वमङ्गलकामदेवस्य समर्पयादे श्रीमहाकर्पूराभ्यं निषादो सर्वमन्त्रस्य